कण्ठे यस्य लसत्कराळगरलं गङ्गाजलं मस्तके वामाङ्के गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहित श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुर्देयात् सदा मङ्गलम्। यो देवैरसुरैर्मुनीन्द्रतनयैर्गन्धर्वयक्षोरगैर्नागैर्भूतलवासिभिर्द्विजवरैः संसेवितसिद्धये या गङ्गोत्तरवाहिनी परिसरे तीर्थैरसङ्ख्यैर्वृता सा काशी त्रिपुरारिराजनगरी देयात् सदा मङ्गलम्। तीर्थानां प्रवरा मनोरथकरी संसारपारापरानन्दा नन्दिगणेश्वरैरुपहिता देवैरशेषैस्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णुस्तपोदीर्घका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम्। येषा धर्मपताकिनी तटरुहा सेवावसन्नाकिनी पश्यत्पातकिनी भगीरथतपःसाफल्यदैव्याकिनी प्रेमारूढपताकिनी गिरिसुता साकेकरालोकिनी कश्यामुत्तरवाहिनी सुरनदी देयात् सदा मङ्गलम्। विघ्नवासनिरासकारण महागण्डस्थलालङ्कृतः सिन्दूरारुणपुञ्जचन्द्रकिरण प्रच्छादिनागच्छविः श्रीविश्वेश्वरवल्लभो गिरिजया सानन्दमानन्दितः स्मेरास्यो मम डुण्ठिराज उदितो देयात् सदा मङ्गलम्। केदारः कलशेश्वरः पशुपतिर्धर्मेश्वरो मध्यमो ज्येष्ठेशो पशुपश्च कन्दुकशिवो विघ्नेश्वरो जम्बुकः चन्द्रेशो ह्यमृतेश्वरो भृगुशिवः श्रीवृद्धकालेश्वरः मध्येशो मणिकर्णिकेश्वर शिवो देयात् सदा मङ्गलम्। गोकर्णस्त्वतभारभूतनुधनु श्रीचित्तगुप्तेश्वरो यक्षेशस्तिलपर्णसङ्गमशिव शैलेश्वरः कश्यपः नागेशोऽग्निशिवो निधीश्वर शिवोऽगस्तीश्वरस्तारकः ज्ञानेशोऽपि पितामहेश्वर शिवो देयात् सदा मङ्गलम्। ब्रह्माण्डं सकलं मनीषितरसैरत्नैः पयोभिर्हरं केलैः पुरायते कुटुम्बनिलयान् शम्भोर्विलासप्रदा नानादिव्यलता विभूषितवपु काशीपुराधीश्वरी श्रीविश्वेश्वरसुन्दरी भगवती देयात् सदा मङ्गलम्। या देवी महिषासुरप्रमथिनी या चण्डमुण्डापहा या शुम्भासुररक्तबीजदमनी शक्रादिभिः संस्तुता या शूलासि धनुश्शरा भयकरा दुर्गादिशं दक्षिणा माश्रित्याश्रितविघ्नसङ्घशमनी देयात् सदा मङ्गलम्। आद्या श्रीर्विकटा ततस्तु विरजा श्रीमङ्गला पार्वती विख्याता कमला विशालनयना ज्येष्ठा विशिष्टानना कामाक्षी च हरिप्रिया भगवती श्रीघण्टघण्टादिका
मौर्या षष्टिसहस्रमातृसहिता देयात् सदा मङ्गलम्। आदौ पञ्चनदं प्रयागमपरं केदारकुण्डं कुरुक्षेत्रं मानसकं सरोमृतजलं शावस्य तीर्थं परं मत्स्योद्धर्यदण्डकाण्डसलिलं मन्दाकिनीजम्बुकं घण्टाकर्णसमुद्रकूपसहितो देयात् सदा मङ्गलम्। रेवाकुण्डजलं सरस्वतीजलं दुर्वासकुण्डं ततो लक्ष्मीतीर्थलवाङ्कुशस्य सलिलं कन्दर्पकुण्डं तथा दुर्गाकुण्डमसीजलं हनुमतः कुण्डं प्रतापोर्जितं प्रज्ञानप्रमुखानि वा प्रतिदिनं देयात् सदा मङ्गलम्। आद्यकूपवरस्तु कालदमनः श्रीवृद्धकूपोपरो विख्यातस्तु पराशरस्तु विदितः कूपस्सरो मानसः जैगीषव्यमुने शशाङ्कर्णुपतेः कूपस्तु धर्मोद्भवख्यातः सप्तसमुद्रकूपसहितो देयात् सदा मङ्गलम्। लक्ष्मीनायकबिन्दुमाधव हरिर्लक्ष्मीर्नृसिंहस्ततो गोविन्दस्वध गोपिका प्रियतम श्रीनारदः केशवः गङ्गाकेशव वामनाख्य तदनु श्वेतो हरिकेशवः प्रह्लादादिसमस्तकेशवगणो देयात् सदा मङ्गलम्। लोलार्को विमलार्कमयूखरविः संवर्तसंज्ञो रविर्विख्यातो द्रुपदुःखकोल्कम् अरुणः प्रोक्तोत्तरार्को रविः गङ्गार्कस्वथवृद्धवृद्धिविबुधा काशीपुरी संस्थिताः सूर्यद्वादशसंज्ञका प्रतिदिनं देयात् सदा मङ्गलम्। आद्याडुण्ठिविनायको गणपतिश्चिन्तामणिः सिद्धिदः सेनाविघ्नपतिस्तु वक्रवदन श्रीपाशपाणिप्रभुः आशापक्षविनायकप्रशकरो मोदादिकषड्गुणो लोलार्कादिविनायकाः प्रतिदिनं देयात् सदा मङ्गलम्। हीरम्बो नलकूभरो गणपतिः श्रीभीमचण्डीगणो विख्यातो मणिकर्णिका गणपतिः श्रीसिद्धिदो विघ्नपः मुण्डश्चण्डमुखश्च कष्टहरण श्रीदण्डहस्तो गणः श्रीदुर्गाख्यगणाधिपप्रतिदिनं देयात् सदा मङ्गलम्। आद्यो भैरवभीषणस्तदपर श्रीकालराजः क्रमात् श्रीसंहारकभैरवस्वधः रुरुश्चोन्मत्तको भैरवः क्रोधश्चण्डकपालभैरववरः श्रीभूतनाथादयो अष्टौ भैरवमूर्तयः प्रतिदिनं देयात् सदा मङ्गलम्। आधातोऽम्बिकया सह त्रिनयन सार्धं गणैर्नन्दितां काशीमाशु विशन्हर प्रथमतो वार्षध्वजेव स्थितः आयातादशदेनवः सुकपिला दिव्यै पयोभिर्हरं ख्यातं तद्वृषभध्वजेन कपिलं देयास्तदा मङ्गलम्। आनन्दाख्यवनं हि चम्पकवनं श्रीनैमिषं खाण्डवं पुण्यं चैत्ररथं त्वशाकविपिनं
रम्भावनं पावनं दुर्गारण्यमधुपि कैरववनं बृन्दावनं पावनं विख्यातानि वनानि वः प्रतिदिनं देयात् सदा मङ्गलम्। अविकुलदलनीलः कालदंष्ट्राकराळः सजलजलदनीलो व्याळयज्ञोपवीतः अभयवरदहस्तो डामरोद्धामनादः सकलदुरितभक्षो मङ्गलं वो ददातु। अर्धाङ्गे विकटा गिरीन्द्रतनया गौरी सती सुन्दरी सर्वाङ्गे विलसद्विभूतिधवलः कालो विशालेक्षणः वीरेशः सहनन्दिभृङ्गिसहितः श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितो किल गुरुर्देयात् सदा मङ्गलम्। यः प्रातः प्रयतप्रसन्नमनसा प्रेमप्रमोदाकुलः ख्यातं तत्र विशिष्टपाद भुवनेशेन्द्रादिभिर्यत्स्तुतं प्रातः प्राङ्मुखमाननोत्तमगतो ब्रूयाशृणोत्यादरात् काशीवासमुखान्यवास्य सततं प्रीतः शिवो धूर्जटिः। इति श्रीमद् आदिशङ्कराचार्य विरचिता काशीविश्वनाथस्तोत्रं सम्पूर्णम्।